हे स्वामिनाथ करुणाकर दीनबन्धो श्रीपार्वतीश मुखपङ्कज पद्मबन्धो श्रीशादिदेव गणपूजित पादपद्मा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेवनुत देवगणाधिनाथ देवेन्द्रवन्द्य मृदु पंकज मंजुपाद देवर्षि नारद मुनीन्द्र सुगीत कीर्ते वल्लीसनाथ मम देहि करावलम्बम् नित्यान्नदान निरताखिल रोगहारिणी तस्मात् प्रदान परिपूरित भक्त कामा श्रुत्यागम प्रणववाच्य निज स्वरूपा वल्लीसनाथ मम देहि करावलम्बम् क्रौञ्चासुरेन्द्र परिखण्डन शक्तिशूल पाशादिशस्त्र परिमण्डित दिव्यपाणि श्रीकुण्डलीश धृततुण्ड शिखीन्द्रवाह वल्लीसनाथ मम देहि करावलम्बम् देवादिदेव रथमण्डल मध्यवेद्य देवेन्द्रपीठ नगरं दृढचापहस्तम् शूरं निहत्य सुरकोटिभिरीड्यमाना वल्लीसनाथ मम देहि करावलम्बम् हारादिरत्नमणियुक्त किरीटहार केयूरकुण्डल लसत्कवचाभिराम हे वीरतारक जया मरबृन्दवन्द्या वल्लीसनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रित गाङ्गतोयै पञ्चामृतैः प्रमुदितेन्द्र मुखैर्मुनीन्द्रैः पट्टाभिषिक्त हरियुक्त परासनाथ वल्लीसनाथ मम देहि करावलम्बम् श्रीकार्तिकेय करुणामृत पूर्ण दृष्ट्या कामादिरोग कलुषीकृत दुष्टचित्तम् भक्त्वा तु मामव कलाधर कान्ति कान्त्या वल्लीसनाथ मम देहि करावलम्बम् सुब्रह्मण्य करावलम्बम् पुण्यं ये पठन्ति द्विजोत्तमः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्य प्रसादतः सुब्रह्मण्य करावलम्बमिदं प्रातरुत्थाय यः पठे कोटिजन्म कृतं पापं तत्क्षणादेव नश्यति। श्री सुब्रह्मण्य भुजंगम् सदा बालरूपापि वेघ्नात्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्यमान्य विधीन्द्रादिमृग्या गणेशाभिधामे विधत्ता श्रियं कापि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदये द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महचेत्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गतामानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमी
रथाब्धे स्तरङ्गालयं यान्ति तुङ्ग तथैवापदसन्निधौ सेवतां मे इति वोर्मिपङ्क्ति नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहन्तम् गिरौ मन्निवासे नरायेधिरूढ सदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढ सदेवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहन्तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमाना पणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन वेद्योतमाना कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्याघना भोगतुङ्ग स्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोर स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृताण्ड निरस्ते भशुण्डान् विशत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्ड सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदा षण्मृगाङ्कायदि स्युः समुद्यन्त एव स्थिताश्चेत् समन्तात् सदा पूर्णबिम्बाकळङ्कैश्च हीना सदा त्वन्मुखाना ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्च कटाक्षावलीभृङ्गसङ्घोज्ज्वलानि सुधास्यन्दिबिम्बाधराणि ससूनु तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयास्यन्दिशो द्वादशस्वीक्षणेषु मयीषत्कटाक्षसकृत्पातितश्चे भवेत्ते दयाशीलकानामहानिः सुताङ्गोद्भवो मेऽसि जीवेति षट्धा जपन्मन्त्रमीशो मुदा जेघ्रतेयान् जगद्भारभृद्भ्यो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिराम चलत्कुण्डलश्रीलसत्कण्डभागः कटौ पीतवासाकरे चारुशक्ति पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेति हस्त्रान् प्रसार्य वयत्यादराच्छङ्करे मातुरं कात् समुत्पत्यतातं श्रयन्तं कुमारं हर
कुमारे ससूनो गुहस्कन्दसेनापते शक्तिपाणे मयूराधिरूढ पुलिन्दान् पजाकान्तभक्तातिहारिन् प्रभो तारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रियेणष्टसन्ध्ये विचेष्टे कफोत्कारिवक्त्रे भयोत्कम्पि गात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं त्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु कोपादहच्छेन्धिभिं धीतिमान्तर्जयत्सु मयूरं समारोह्य माभैरिति त्वं पुरशक्तिपाणेर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम् न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनाम हतस्तारकसिंहवक्त्रस्य दैत्यः ममान्तर्हृदि स्थं मनक्लेशमेकं नाहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयास प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते दृशिस्कन्दमूर्ते श्रुतौ स्कन्दकीर्तेर्मुखे मे पवित्रं सदा तच्चरित्रम् करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना ममाशेषभावा मुनीनामुताहो नृणां भक्तिभाजमभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्त्यजानामपि स्वर्थदाने गुहादेवमन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गपशुर्वा नरो वाथ नारी गृहे ये मदीयाः यजन्तो नमन्त स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगा पक्षिणोदं शकाये च दुष्टा तथा व्याधयो बाधकाये मदङ्गे भवच्चक्तितीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ अहं चातिबालो भवान् लोकतात क्षमस्वापराधं समस्तं महेश नमः केकिनेशक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तो
भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं य पठेत् भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान् कलत्रं धनं दीर्घमायु लभेत् स्कन्दसायोज्यमन्तेन रसः। इति श्री परमहंस परिव्राजकाचार्यस्य श्री गोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवत कृतो श्री सुब्रह्मण्य भुजङ्गम्। स्कन्द उवाच ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्। ब्रह्मोवाच वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। अस्य श्रीअङ्गारकस्तोत्रमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। अङ्गारको देवता मम ऋणविमोचनार्थे जपे विनियोगः। ध्यानं रक्तमाल्याम्बरधर शूलशक्ति गदाधरः चतुर्भुजो मे शगतो वरदश्च धरासुतः। अथ स्तोत्रम् मङ्गलो भूमिपुत्रश्चारुणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः लोहितो लोहिताङ्गश्च सामगायी कृपाकरः धर्मराजकुजो भौमो भूमिजो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः भूतिदो ग्रहपूज्यश्च वक्त्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्य संशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तथा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा। ऋणरेखा प्रकर्तव्या दग्धाङ्गारैस्तदग्रतः 27 नामानि पठित्वा तु तदन्तिके ताश्च प्रमार्जयेत् पश्चाद्वामपादेन संस्पृशन्। एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनाचिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। शत्रवश्च हता येन भौमेन महितात्मना सप्रीयतां तु भौमोऽद्य तुष्टो भूयात् सदा मम। मूलमन्त्रः अङ्गारक महीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेष ऋणमाशु विमोचय। अर्घ्यम् भूमिपुत्र महातेजस्वेदोद्भव पिनाकिनः ऋणात्तस्त्वां प्रपन्नोऽस्मि गृहाणाख्यं नमोऽस्तु ते। इति ऋणविमोचन अङ्गारकस्तोत्रम्। ॐ श्री अङ्गारकाष्टोत्तरशतनामस्तोत्रम्। महिसुतो महाभागो मङ्गलो मङ्गलप्रदः
सुखप्रदः वक्रस्तम्भादिगमनो वरेण्यो वरदः सुखी वीरभद्रो विरूपाक्षो विदूरस्थो विभावसुः नक्षत्रचक्रसञ्चारी क्षत्रपक्षात्रवर्जितः क्षयवृद्धि विनिर्मुक्तः क्षमायुक्तो विचक्षणः अक्षीणफलदचक्षुर्गोचर शुभलक्षणः वीतरागो वीतभयो विज्वरो विश्वकारणः नक्षत्रराशिसञ्चारो नानाभयनिकृन्तनः कमनीयोदयासार कनत्कनकभूषणः भयघ्नो भव्यफलदो भक्ताभयवरप्रदः शत्रुहन्ता समोपेत शरणागतपोषकः साहससद्गुणाध्यक्षः साधुः समरदुर्जयः दुष्टदूरशिष्टपूज्यः सर्वकष्टनिवारकः दुश्चेष्टवारको दुःखभञ्जनो दुर्धरो हरिः दुःस्वप्नहन्ता दुर्धर्षो दुष्टगर्वविमोचकः भरद्वाजकुलोद्भूतो भूसुतो भव्यभूषणः रक्ताम्बरो रक्तवपुर्भक्तपालनतत्परः चतुर्भुजो गदाधारी मेषबाहोमितासनः शक्तिशूलधरः शस्त्रविद्याविशारदः तार्किकस्तामसाधार तपस्वी ताम्रलोचनः तप्तकाञ्चनसङ्काशो रक्तकिञ्जल्कसन्निभः गोत्राधिदेवो गोमध्यचरो गुणविभूषणः अश्रुगङ्गारको वन्ति देशाधीशो जनार्दनः सूर्ययाम्यप्रदेशस्थो यौवनो याम्यदिङ्मुखः त्रिकोणमण्डलगतस्त्रिदशाधिपसन्नुतः शुचिः शुचिकरः शूरो शुचिवस्य शुभावहः मेषवृश्चिकराशेषो मेधावीमितभाषणः सुखप्रदः सुरूपाक्ष सर्वाभीष्टफलप्रदः इति श्री अङ्गारकाष्टोत्तरशतनामस्तोत्रम् श्रीराहु अष्टोत्तरशतनामस्तोत्रम् शृणु नामानि राहोश्च संहिकेयो विधुन्तुदः सुरशत्रुस्तमश्चैव फणिगार्ग्यायणस्तथा सुरागुर्नीलजीमूतसङ्कासश्च चतुर्भुजः खड्गखेटकधारी च वरदायकहस्तकः शूलायुधो मेघवर्णकृष्णध्वजपताकवान् दक्षिणाशामुखरतस्तीक्ष्णदंष्ट्रधराय च शूर्पाकारासनस्थश्च गोमेदाभरणप्रियः माषप्रियः कश्यपश्रीनन्दनो भुजगेश्वरः उल्कापातजनिः शूलीनिधिपः कृष्णसर्पराट् विषज्वलावृतास्योत्थ शरीरो जात्यसम्प्रदः रवीन्दुभीकरश्छाया स्वरूपी कठिनाङ्गकः विषच्चक्रच्छेदक्रोधकराळास्यो भयङ्करः क्रूरकर्मा तमोरूप
श्यामात्मा नीललोहितः किरीटी नीलवसनः शनिसामन्तवत्मगः चाण्डालवर्णोऽथाश्वक्ष भवो मेषभवस्तथा शनिवत्फलदः शूरोपसव्यगतिरेव च उपरागकरः सूर्यहिमांशुच्छविहारकः नीलपुष्पाविहारश्च ग्रहश्रेष्ठोऽष्टमग्रहः कबन्धमात्रदेहश्च यातु धानकुलोद्भवः गोविन्दवरपात्रं च देवजाते प्रविष्टकः क्रूरो घोरस्य निर्मितं शुक्रमित्रमगोचरः माने गङ्गास्नानदाता स्वगृहे प्रबलाढ्यकः शत्रुहेन्यबलधृच्चतुर्थे मातृनाशकः चन्द्रयुक्ते तु चण्डालजन्मसूचक एव तु जन्मसिंहे राज्यदाता महाकायस्तथैव च जन्मकर्ता विधुरिपुमत्तको ज्ञानदश्च सः जन्मकन्या राज्यदाता जन्महानिद एव च नवमे पितृहन्ता च पञ्चमे शोकदायकः योने कलत्रहन्ता च सप्तमे कलहप्रदः षष्ठे तु वित्तदाता च चतुर्थे वैरदायकः नवमे पापदाता च दशमे शोकदायकः आदौ यशप्रदाता च अन्ते वैरप्रदायकः कालात्मा गोचराचारो धने चास्य ककुत्प्रदः पञ्चमेधिषणाशृङ्गद स्वर्भानुत्फली तथा महासौख्यप्रदायी च चन्द्रवैरी च शाश्वतः सुरशत्रुपापग्रहः शाम्भवः पूज्यकस्तथा पाटीरपूरणश्चाथ पैठेन सकुलोद्भवः दीर्घकृष्णो तनोर्विष्णु नेत्रारित्येव दानवो भक्तरक्षो राहुमूर्तिः सर्वाभीष्टफलप्रदः एतद्राहुग्रहस्योक्तं नाम्नामष्टोत्तरं शतं श्रद्धयो यो जपेन्नित्यं मुच्यते सर्वसङ्कटात् सर्वसम्पत्करस्तस्य राहुरिष्टप्रदायकः इति श्रीराहु अष्टोत्तरशतनामस्तोत्रम्। नमस्ते नमस्ते गुहातारकारे नमस्ते नमस्ते गुहशक्तिपाणे नमस्ते नमस्ते गुहदेव्यमूर्ते क्षमस्व क्षमस्व समस्तापराधम् नमस्ते नमस्ते गुहदानवारे नमस्ते नमस्ते गुहचारुमूर्ते नमस्ते नमस्ते गुहपुण्यमूर्ते क्षमस्व क्षमस्व समस्तापराधम् नमस्ते नमस्ते महेशात्मपुत्र नमस्ते नमस्ते मयूरासनस्थ नमस्ते नमस्ते सरोद्भूतदेव क्षमस्व क्षमस्व समस्तापराधम् नमस्ते नमस्ते स्वयं ज्योतिरूप नमस्ते नमस्ते परं ज्योतिरूप नमस्ते नमस्ते जगं ज्योतिरूप क्षमस्व क्षमस्व समस्तापराधम् नमस्ते नमस्ते
नमस्ते नमस्ते गुहलोकपाल नमस्ते नमस्ते गुहधर्मपाल नमस्ते नमस्ते गुहसत्यपाला क्षमस्व क्षमस्व समस्तापराधम् नमस्ते नमस्ते गुहलोकदीप नमस्ते नमस्ते गुहबोधरूप नमस्ते नमस्ते गुहगानलोल क्षमस्व क्षमस्व समस्तापराधम् नमस्ते नमस्ते महादेवसूनो नमस्ते नमस्ते महामोहहारिन् नमस्ते नमस्ते महारोगहारिन् क्षमस्व क्षमस्व समस्तापराधम् इति श्रीसुब्रह्मण्यापराधक्षमापणस्तोत्रम् ॐ श्रीकार्तिकेयाष्टोत्तरशतनामस्तोत्रम् शक्तिहस्तं विरूपाक्षं शिखिवाहं षडाननं दारुणं रिपुरोगघ्नं भावये कुक्कुटध्वजम् इति ध्यानम् स्कन्दो गुहः षण्मुखश्च फालनेत्रसुतः प्रभुः पिङ्गळः कृत्तिकासूनुः शिखिवाहो द्विषड्भुजः द्विषण्नेत्रशक्तिधरः पिशितासप्रभञ्जनः तारकासुरसंहारी रक्षो बलविमर्दनः मत्तः प्रमत्त उन्मत्तः सुरसैन्यसुरक्षकः देवसेनापति प्राज्ञ कृपालुर्भक्तवत्सलः उमासुतशक्तिधरः कुमारः क्रौञ्चधारणः सेनानीरग्निजन्मा च विशाखः शङ्करात्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अनन्तमूर्ति रक्षोभ्य पार्वती प्रियनन्दनः गङ्गासुतः शरोद्भूत आहोत पावकात्मजः जृम्भः प्रजृम्भ उज्जृम्भः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णः सुमनोहरः चतुर्वर्ण पञ्चवर्णः प्रजापतिरहस्पतिः अग्निगर्भः समीगर्भो विश्वरेतासुरारिः हरिद्वर्णः शुभकरो पटुश्च वटुवेशभृत् पूषागभस्तिर्गहन चन्द्रवर्णकलाधरः मायाधरो महामायी कैवल्यशङ्करात्मजः विश्वयोनिरमेयात्मा तेजोनिधिरणामयः परमेष्ठी परब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्या भर्ता च महासारस्वतावृतः आश्रितोऽखिलदाता च चोरघ्नो रोगनाशनः अनन्तमूर्तिरानन्द शिखण्डीकृतकेतनः दम्भः परमडम्भश्च महाडम्भो वृषाकपिः कारणोपात्तदेहश्च कारणातीतविग्रहः अनीश्वरो मृतप्राण प्राणायामपरायणः विरुद्धहन्ता वीरघ्नो रक्तश्यामगलोऽपि च सुब्रह्मण्यो गुहप्रीतो ब्रह्म
क्षयफलप्रदः। इति श्रीसुब्रह्मण्याष्टोत्तरशतनाम